सर्वेभ्यः नमो नमः। मम नाम मनस्विता। अहं तिरुपतिस्थ राष्ट्रीयसंस्कृतविश्वविद्यालये अनुसन्धानप्रकाशनविभागस्य भारतीयज्ञानपरम्परायाम् इंडियन् नॉलेज सिस्टम्स् मध्ये आचार्यछात्रा अस्मि। अस्माकं राष्ट्रीयसंस्कृतविश्वविद्यालये भारतसर्वकारद्वारा तथा ICAS डिविजन् द्वारा आयोजित इंडियन् नॉलेज सिस्टम्स् मध्ये मया इंटर्नशिप् कृतम् आसीत्। तत्र मया 5 पत्राणि लिखितानि सन्ति। तानि यथा भारतीयमनोविज्ञानस्य महत्त्वं, भारतीयमतानुसारं स्मृतिः तस्य स्वरूपं च, पतञ्जलियोगानुसारं स्मृतिः, एवञ्च भारतीय अनुसन्धानस्य महत्त्वं तस्य प्रकाराश्च, रामायणे व्यक्तित्वविकासः इति। मनोविज्ञानस्य अध्ययनेन स्वयम् अन्येषां मानसिकस्थितेः विश्लेषणं कथं करणीयम्, एवञ्च मनोविज्ञानस्य साहाय्येन मानवस्वभावस्य तथा आचरणस्य बोधः स्पष्टरूपेण अहं ज्ञातवती। वस्तुतः सैकालजि इति अत्यन्तगम्भीरः विषयः तथा लोकप्रसिद्धमपि अस्ति। तादृशशास्त्रम् अस्माकं भारतीयवाङ्मये अस्ति इति अहं बहु आश्चर्यं प्राप्तवती। वस्तुतः मनोविज्ञानस्य विषये अहं किञ्चित् जानामि, प्रायः सर्वेषामपि किञ्चित् ज्ञानम् अस्ति। परन्तु भारतीयमनोविज्ञानस्य विषये अहं पूर्वं सम्यक्तया न जानामि स्म, तथा प्रायः सर्वेपि न जानन्ति। सैकालजि नाम मनोविज्ञानं नाम पाश्चात्यानामेव शास्त्रमस्ति, ततः एव अत्र आगतमस्ति, तेषामेव विद्या अस्ति सा। तत्रापि तस्मिन्नपि बहवः पाश्चात्याः शोधकार्यम् इत्यादि कृतवन्तः इति वयं सर्वे जानीमः। परन्तु भारतीयमनोविज्ञानम् इति यदस्ति, पाश्चात्यानां पूर्वमेव भारतीयज्ञानपरम्परायां मनोविज्ञानशास्त्रं निगूढरूपेण उल्लिखितं वर्तते। एवञ्च बहुषु उपनिषत्सु, शास्त्रेषु, वेदेषु अपि मनोविज्ञानं बहुधा उल्लिखितं वर्तते। अनेन इंटर्नशिप् द्वारा नैकानां विषयाणां ज्ञानं प्राप्तवती अहम्। अनेन महान् सन्तोषः जायते। एतादृश अवकाशं दत्तवद्भ्यः सर्वेभ्यः अपि भूरिशः धन्यवादं व्याहरामि। अग्रेपि एतादृशकार्यक्रमेषु भारतीयज्ञानपरम्परायाम् इंडियन् नॉलेज सिस्टम्स् मध्ये इंटर्नशिप्स् मध्ये अपि अहं कार्यं कर्तुम् इच्छामि, सन्तोषेण भागं ग्रहीतुम् इच्छामि। धन्यवादाः।